सर्वेपि एते विषयाः अस्माभिः ज्ञातुं शक्याः एव यदिदं महाभारतं नाम काव्यं धर्मशास्त्रम् अर्थशास्त्रम् एवं मोक्षशास्त्रं च भवति इति। परन्तु महाभारते कामशास्त्रस्य किञ्चन अश्रुतपूर्वं मुखमपि वर्तते इति सर्वैः अपि न नितरां ज्ञायते। यद्यपि काम इत्यस्य अनेके अर्थाः वर्तन्ते एव। काम इति तु अपेक्षा, कस्मिन् जडपदार्थविशेषे अथवा चेतनपदार्थविशेषे वा या आसक्तिः जीवस्य भवति सः सर्वोऽपि कामः इत्युच्यते। तथापि जीवने अस्मिन् नरलोके जातस्य पुरुषस्य यः कामः अस्मिन् महाभारते संवर्ण्यते सः कामजीवनं प्रेमजीवनं वा गृहस्थजीवनं वा इति रूपेण स्वीकृत्य गृहस्थाश्रमस्य महती पतिपत्न्योः महत्त्वं यथा महाभारते वेदव्यासेन तस्य कर्त्रा नैकविधानां पात्राणां द्वारा सूच्यते इत्येतत् अस्मिन् भागे अवलोकयामस्तावत्। महाभारतस्य आदिपर्वण्येव एवं सूचयति व्यासः, अस्य काव्यस्य कवयो न समर्था विशेषणे गृहस्थस्य शेषास्तय युवाश्रमाः इति। इदं तु महाभारतं बृहत् काव्यम्। अस्य काव्यस्य विशेषणे अन्यत् किञ्चित् श्रेष्ठं काव्यं महाभारतादपि श्रेष्ठं काव्यं रचयितुं न कोऽपि कविः अस्मिन् लोके शक्तः अनुभूयते, दृश्यते, श्रूयते वा। विशेषणे गृहस्थस्य शेषास्तय युवाश्रमाः। अस्मिन् लोके 4 आश्रमाः वर्तन्ते, ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमः इति। तेषां मध्ये गृहस्थाश्रमं लङ्घयितुं न कोऽपि अन्यः आश्रमः समर्थो वर्तते। यतः सर्वेप्येते अन्ये आश्रमाः 3 आश्रमाः, ब्रह्मचर्याश्रमः, वानप्रस्थाश्रमः, गृहस्थाश्रमश्च, अर्थात् तस्मिन् आश्रमे वर्तमानाः साधकाः जीवाः ते सर्वे अपि गृहस्थाश्रममेव, अर्थात् गृहस्थाश्रमे वर्तमानं गृहस्थमेव आश्रित्य जीवन्ति। अतएव यथा अन्ये आश्रमाः गृहस्थाश्रमं लङ्घयितुं यथा नैव शक्ताः, तथा अन्यानि काव्यानि इदं महाभारतं काव्यं लङ्घयितुं नैव प्रभवेयुः इति शास्त्रस्य सारः वर्तते। अस्य महाभारतस्य सारः वर्तते। महाभारतस्य अनेकविधे श्लोकेषु, नैकविधेषु अध्यायेषु अनेकानि पात्राणि, युधिष्ठिरप्रभृतीनि पात्राणि पतिपत्न्योः जीवनस्य, गृहस्थजीवनस्य महत्त्वं वर्णयन्ति। एवं कश्चन श्लोकः पत्नीविषये महाभारते श्रूयते। धर्मार्थकाममोक्षाणां परस्परविरुद्धानां कथमेकत्र संगमः इति कश्चन प्रश्नः, यक्षप्रश्नः, उद्योगपर्वणि, वनपर्वणि। यक्षः युधिष्ठिरम् एवं पृच्छते, यद्यपेते धर्मार्थकामाः परस्परं विरुद्धाः, किन्तु परस्परविरुद्धानां तेषां संगमः किं साध्यः वर्तते अथवा असाध्य एव? किं भवतः मन्तव्यम् अस्मिन् वर्तते इति युधिष्ठिरं पृच्छति यक्षः। युधिष्ठिरस्तु एवं सूचयति, यदा धर्मश्च भार्या च परस्परवशानुगौ धर्मार्थकाममोक्षाणां तदा संगमः इति। यदा धर्मश्च भार्या च, कस्यचन पुरुषस्य धर्मः, तस्यैव च भार्या
यदा परस्पर वशानुगौ भवन्ति तदा धर्मार्थकाममोक्षाणाम् एकत्र संगमः भवति इति युधिष्ठिरस्य मन्तव्यं वर्तते। अतीव महत्वपूर्णमिदं युधिष्ठिरस्य उत्तरं, यतः युधिष्ठिरः यमधर्मस्य अवतारभूतः, सः धर्मदेवता। कथं धर्मस्य आचरणं कर्तव्यं, कः धर्मः, को वा अधर्मः इत्यस्य सारं स एव जानाति। सः युधिष्ठिरः एवं वदति, यदा धर्मस्य भार्या च, अस्माकं धार्मिकं जीवनं भार्या, अस्माकं दाम्पत्यजीवनं च परस्परवशानुगम्, अस्माकं दाम्पत्यजीवनं धर्म अनुसारि भवेत्, अपि च अस्माकं धार्मिकं जीवनं दाम्पत्यजीवनं न कदाचित् परित्यजेत्। एते जनाः अस्मिन् लोके सर्वे अत्र दृश्यन्ते एव। कर्मठं जीवनं ते जीवन्ति, परन्तु दाम्पत्यजीवने काचन तीव्रा निरासक्तिः तेषु दृश्यते। एवं च गृहस्थजीवनस्य कार्याणि च परित्यज्य ते धर्ममार्गे एव वर्तामहे इति भावयन्ति आत्मानः। तेषां च धार्मिकजीवनस्य एवं दाम्पत्यजीवनस्य च समावेशाभावात्, दाम्पत्यजीवनस्य तिरस्कारात् महती वेदना तेषां सर्वेषां जीवने अनुभूयमाना दृश्यते। परन्तु अयं सन्देशः युधिष्ठिरस्य वर्तते। धार्मिकं जीवनं जीवन्नपि पुरुषः दाम्पत्यजीवनं नैव परित्यजेत्, दाम्पत्यजीवनं न परित्यजेत्, पत्नीं वा पुत्रान् वा नैव कदाचित् अवगणयेत् सः गृहस्थः। अन्योपि श्लोकः युधिष्ठिरस्य अन्यरूपेण, धर्म एव युधिष्ठिररूपेण विदुररूपेण च सञ्जातः इति सर्वैरस्माभिः ज्ञातमेव। स एव विदुरः कदाचित् एवमाह धृतराष्ट्रं राजानं प्रति, षडिमानि विनश्यन्ति मुहूर्तम् अनवेक्षणात् गावस्सेवा कृषिर्भार्या विद्या वृषलसङ्गतिः इति। इमानि षट् वस्तूनि अनवेक्षणात्, तिरस्कारात्, परित्यागात् नष्टानि भवन्ति। कान्येतानि वस्तूनि? गावः, सेवा, कृषिः, भार्या, विद्या, वृषलसङ्गतिः। गावः गोसम्पत्, सेवा तस्य साधकस्य वृत्तिः, कृषिः कृषिकार्यं, भार्या अयं विषयः अत्र मया सूच्यते। भार्या इति दाम्पत्यजीवनं, कृषिर्भार्या, विद्या, यदा विद्या सम्पादिता अपि केनचन कारणेन अनवेक्षिता भवति तदा सा नष्टा भवति। विद्या वृषलसङ्गतिः, वृषलाः इति दासाः। यद्यपि कश्चन पुरुषः महान् धनिकः अनेकैः दासैः परिवृतश्च, तथापि दासानाम् अनवेक्षणात् ते सर्वेपि दासाः निरुपयुक्ताः भवन्ति। अस्य स्वामिनः वाक्यं नैव कुर्वन्ति ते। अतः अयं स्वामी भ्रष्टो भवति, दासाः अपि भ्रष्टाः भवन्ति। अतः एतानि षट् वस्तूनि नैव तिरस्कर्तव्यानि। सर्वदा अपि एतेषां षड् वस्तूनां विषये निरन्तरम् आदरणं, निरन्तरम् अवेक्षणं च कर्तव्यमेव। तेषु महत्वपूर्णम् इदं वस्तु भार्या नाम। भार्या महत्वं स एव युधिष्ठिरः यक्षप्रश्ने सूचयति। सर्वेषाम् अस्माकं महाभारतस्य अध्येतॄणाम् एवं भावस्तु वर्तते। अर्जुनः
अथवा कृष्णो वा दाम्पत्यजीवनस्य सुखं उचितरूपेण अन्वभूताम्, परन्तु युधिष्ठिरोऽयं सर्वदा न्यायाचरणे धर्माचरणे च तत्परः, दाम्पत्यजीवनम् उचितरूपेण मनोज्ञरूपेण च नैव अनुबभूव इति सर्वैः अस्माभिः श्रूयते। परन्तु सः युधिष्ठिरः एवं यक्षं वदति, किं स्विद्मित्रं गृहे सतः इति यक्षस्य प्रश्नः। गृहे वर्तमानस्य पुरुषस्य मित्रं किम्? अयं प्रश्नः। कार्यक्षेत्रे उद्योगक्षेत्रे अनेकानि मित्राणि भवन्ति, व्यवहारक्षेत्रेपि अनेकानि मित्राणि भवन्ति। एवं सर्वत्र अस्माकं जीवने अनेकानि मित्राणि तु भवन्त्येव, परन्तु गृहे वर्तमानस्य भार्यामित्रं गृहे सतः, अस्माकं गृहे सदने वर्तमानस्य, गृहे सतः गृहस्थाश्रमे वर्तमानस्य भार्या एव मित्रं, नास्ति भार्यासमं मित्रं। भार्यासमं मित्रं तु न कदापि कस्यापि गृहस्थस्य वर्तते। किं स्वित् दैवकृतः सखा? अन्यः कश्चन प्रश्नः तस्यैव यक्षस्य। दैवदत्तः सखा कः इति। तस्यापि समानमिदम् उत्तरं, भार्या दैवकृतः सखा इति युधिष्ठिरस्य। पतिपत्न्योः मध्ये न केवलं ज्येष्ठकनिष्ठभावः भवेत्, परन्तु प्रेमपूर्णं सख्यं फ्रेंडशिप अपि भवेत् पतिपत्न्योः मध्ये इति महाभारतस्य अस्मिन् भागे श्रूयते। न केवलम् आधुनिकेषु शास्त्रेषु आधुनिकेषु जीवनपद्धतिविशेषेषु अयं सख्यविशेषः प्रेमपूर्णः कामपूर्णश्च सख्यविशेषः न केवलम् आधुनिकेन मार्गेण आधुनिकैः शास्त्रैः वा अस्माभिः ज्ञातव्यं भवति, परन्तु प्राचीने महाभारतसदृशे काव्ये एव पतिपत्न्योः मध्ये यः अपेक्षितः सख्यपूर्णः सम्बन्धः सः सूच्यते। अतः दैवकृतः सखा, दैवेन दत्तः सखा अयमेव, सखी इयमेव। इयं सखी पत्युः, पतिश्च स्वस्य पत्न्याः सखा भवति। मैरेजेस् आर् मेड् इन् हेवन् आङ्ग्लभाषासु इदं श्रूयते एव, सर्वैः ज्ञातमेव। सर्वेऽपि विवाहाः स्वर्गलोके एव निर्णीताः भवन्ति इति। सोऽयं विशेषः, सोऽयं इदं वाक्यं यः आङ्ग्लसाहित्ये श्रूयते, तस्य मूलरूपं वाक्यम् इदं महाभारते श्रूयते। दैवकृतः सखा, दैवेन दत्तः सखा पत्नी एव। अस्मिन् विषये स्वयं भगवान् अपि कृष्णः हरिवंशे अन्येषु ग्रन्थेषु च एवं सूचयति। दक्षिणाभिः सहैव इदं मदधस्तात् जगत्सदा धन्याश्चर्योऽहमेवैको मित्रं मे दक्षिणारमा। अहं यद्यपि सर्वोत्तमः, परन्तु सर्वोत्तमस्य सकल देवादिदेवस्य मम दक्षिणाशब्दवाच्या लक्ष्मीदेवी मित्रं वर्तते इति। एवं च भगवान् अपि स्वस्य पत्नीं मित्रत्वेन सम्भावयति। इदं तु तस्यैव भगवतः प्रतिबिम्बभूतानां सर्वेषाम् अस्माकं महत्त्वपूर्णमेकं सन्देशं ददाति, पाठं च सूचयति, यत् पतिपत्न्योः मध्ये न केवलं ज्येष्ठकनिष्ठ सम्बन्धपूर्णः सम्बन्धः भवेत्, किन्तु काचन मधुरा मैत्री, मधुरं सख्यमपि भवेत्। तेनैव सख्येन मैत्रीभावेन सम्पादितेन जीवनं सुन्दरं भवति। यद्यपि जीवनमेतत् अनित्यं जीवनम् अशाश्वतमिदं, तथापि कश्चन अल्पो वा भवेत् सुखः अस्मिन् संसारे वर्तते एव।
विरक्तिस्तु विविध सांसारिक सुख दुःख दर्शनेन भवति इति शास्त्रैः उच्यते। न केवलं दुःखानां दर्शनेन विरक्तिः भवति साधकस्य, किन्तु सुखानपि अनुभूय सुखान्यप्यनुभूय दुःखान्यप्यनुभूय समग्रम् अभेद्यं वैराग्यं साधकस्य भवति। तस्य वैराग्यस्य सम्पादनार्थम् अयं साधकः अस्मिन् जीवने पतिपत्न्योः मध्ये यः कामप्रेमपूर्णः मैत्रीविशेषः सख्यविशेषः वर्तते तं न उल्लङ्घयेत्। अतीव जागरूकेण भूत्वा सा मैत्री रक्षितव्या भवति। तेनैव च उभयोः मध्ये महान् सौहार्दः महती च प्रीतिः जीवने संगच्छते। तेनैव च परलोकस्य साधनम् अध्यात्मसाधनमपि तस्य सुलभं भवति। अयमेकः महान् विशेषः अन्येषु वैद्यशास्त्रेषु मनोलैङ्गिकशास्त्रेषु वा नैव प्रतिपादितः। केवलं महाभारते शान्तिपर्वणि अनुशासनपर्वणि वा प्रतिपादितः श्रूयते यत् स्त्रीपुंसयोः संप्रयोगे प्रीतिरभ्यधिकामथा। यदा स्त्रीपुरुषयोः मध्ये संप्रयोगः मिलनं भवति तदा स्त्रियाः एव अधिकं सुखं भवति इति। अयं च प्रतिपाद्य विषयविशेषः न केषुचन अन्येषु आधुनिकशास्त्रेषु मया तु न पठितः। स्यान्नाम अन्यत्र कुत्रचित्, परन्तु अयं सूक्ष्मः न सर्वैः पुरुषैः नापि स्त्रीभिः अयं विशेषः ज्ञात इति चिन्तयामि। स्त्रीपुंसोः संप्रयोगे प्रीतिरभ्यधिका स्त्रियाः एव मता इति भङ्गास्वर नाम्नः राज्ञः सन्देशः अनुशासनपर्वणि श्रूयते। एवं च या प्रीतिः स्त्रिया अभ्यधिका प्रीतिः पुरुषापेक्षया अभ्यधिका प्रीतिः मिलने अनुभूयते, तस्याः प्रीतेः तस्य सुखस्य संवर्धनार्थं कश्चन प्रयत्नः पत्या च अवश्यं करणीयः। यः अल्पोपि यत् अल्पमपि सुखम् अस्मिन् सांसारिकजीवने वर्तते तदपि सुखम् अनुभूय दुःखानि च अनुभूय तदनन्तरमेव अखण्डं शाश्वतं च वैराग्यं तेन सम्पादनीयं भवति। भगवानपि श्रीकृष्णः यथा सर्वाणि सुखानि अनुभूव इति महाभारतस्य खिलभागे हरिवंशे एवं भागवते च संवर्णितमेव। 16 स्त्रीसहस्रेशः सः भगवान् सर्वाः अपि स्त्रियः एवं रञ्जयामास। न काञ्चन तल्पमागतां स्त्रियं सह पत्नीं सह परिजहार। दृष्ट्वा दृष्ट्वा जहर्षरे दर्पणे कमलेक्षणाः करजद्विजचिह्नानि कुचादर गतानि याः। दृष्ट्वा दृष्ट्वा जहर्षरे दर्पणे कमलेक्षणाः इति हरिवंशः महाभारतस्य खिलभागं सूचयति। सर्वाः अपि कृष्णस्य वरस्त्रियः भगवता कृष्णेन यानि सुखानि अनुभूतानि तानि सुखानि स्मृत्वा स्मृत्वा जहर्षिरे इति सर्वेषाम् अस्माकं प्रतिबिम्बभूतः सः भगवान् कृष्णः यथा गार्हस्थ्यजीवनं सुखपूर्णं कृत्वा सुखमपि ताभ्यः वरस्त्रीभ्यः दत्त्वा सन्देशमेकं सर्वेषाम् अस्माकं गृहस्थानां ददौ इति महाभारते हरिवंशे भागवतादिषु च श्रूयते। एवं च कामजीवनस्यापि एवं
लङ्घनं न कर्तव्यम् कामजीवनस्य यन्महत्त्वं वर्तते प्रेमस्य कामस्य वा या महती वर्तते सा सर्वैरपि अनुभूतव्या एव इति महाभारतस्य सन्देशः वर्तते कामस्य विषये। श्रीकृष्णार्पणमस्तु।